सूर्यनारायणं वंदे देवीं त्रिपुरसुंदरीं गुरून् अधिगतार्थांश्च निरन्तरमहं भजे। बालानां शास्त्रसिद्धार्थ लेशबोधाय धीमतां मीमांसा परिभाषेयं क्रियते कृष्णैज्वना। मंगलश्लोकः मीमांसा परिभाषा इत्याख्यः ग्रन्थः श्रीमता कृष्णैज्वना विरचितः। ग्रन्थस्य आदौ मंगलं करोति, तत्र विशिष्य सूर्यनारायणं वन्दे देवीं त्रिपुरसुन्दरीं। कं कं नमति इत्युक्ते प्रथमं सूर्यनारायणं। सूर्यनारायणं वन्दे इत्यत्र सूर्यनारायणः कृष्णयज्वनः यः अस्ति ग्रन्थकर्ता तस्य तावत् पिता इत्यपि कदाचित् श्रूयते। अनन्तरं भगवतः अपि सूर्यनारायणस्य नमस्कारः इत्यपि वक्तुं शक्यते। विशिष्य सूर्यनारायणं पितॄन् उद्दिश्य नमनं करोति। अनन्तरम् इष्टदेवतां देवीं त्रिपुरसुन्दरीं, त्रिपुरसुन्दरी मातरम् अपि अयं ग्रन्थकर्ता नमति। अनन्तरं गुरून् अधिगतार्थांश्च, गुरून् अपि अधिगतार्थान् सम्यक् रूपेण शास्त्रेषु कृतभूरिपरिश्रमाः वर्तन्ते तस्य गुरवः। गुरुपरम्परायां ये समागताः सन्ति तान् सर्वान् गुरून् अपि नमनं करोति, गुरून् उद्दिश्यापि नमस्कारं करोति। निरन्तरम् अहं भजे। निरन्तरं यतोहि शिष्यरूपेण स्थित्वा सः निरन्तरं सर्वदा पितरं त्रिपुरसुन्दरीं गुरून् च नमति, निरन्तरं नमस्कारं करोति, भजते भजति नमस्कारं करोति इत्यर्थः। अनन्तरं ग्रन्थस्य अस्य उपक्रमः अस्मिन् आगामिनि अनन्तरश्लोके कृतः वर्तते। बालानां शास्त्रसिद्धार्थलेशबोधाय धीमतां। कदाचित् धीमता इत्यपि प्रिंट् दृश्यते। बालानां शास्त्रसिद्धार्थलेशबोधाय। शास्त्रसिद्धार्थ इत्यत्र शास्त्रसिद्धान्त इत्यपि कदाचित् श्रूयते, किन्तु शास्त्रसिद्धार्थलेशबोधाय धीमतां मीमांसा परिभाषेयं क्रियते कृष्णयज्वना। कृष्णयज्वना मीमांसा परिभाषा इत्याख्येयः ग्रन्थः प्रणीतः वर्तते। किमर्थम् इत्युक्ते शास्त्रसिद्धार्थलेशबोधाय। शास्त्रसिद्धार्थलेशः इत्यस्य कः अर्थः इत्युक्ते शास्त्रे, मीमांसाशास्त्रे बहवः सिद्धान्ताः सन्ति, किन्तु सर्वेषां सिद्धान्तानां तत्र बोधनम् एकस्मिन् ग्रन्थे एकदा एकत्र न भवति। किन्तु स्थालीपुलाकन्यायेन प्रकरणग्रन्थः, अयं ग्रन्थः प्रकरणग्रन्थः। अतः अस्मिन् प्रकरणग्रन्थे तत्र केचन सिद्धान्ताः, शास्त्रसिद्ध अर्थाः, तान् शास्त्रसिद्ध अर्थान् स्वीकृत्य बालानां, धीमतां बालानां बोधाय, बालकानां कृते, बुद्धियुक्तानां बालकानां, समर्थानां बालकानां कृते बोधनाय मीमांसा परिभाषा इति आख्येयः ग्रन्थः, प्रकरणग्रन्थः मीमांसा शास्त्र संबद्धः प्राथमिक ग्रंथरूपेण तो मीमांसा परिभाषा प्राथमिकः ग्रंथः
अनन्तरं भवति अर्थसङ्ग्रहः, अनन्तरं भवति न्यायप्रकाशः। एवं प्रकारेण ग्रन्थानां परम्परा मीमांसाशास्त्रे विद्यते। अतः इदानीं मीमांसा यथा वेदान्तपरिभाषा इति वेदान्ते उच्यते, एवमेव मीमांसाशास्त्रेपि मीमांसापरिभाषा इति एकः ग्रन्थः कृष्णयजुना प्रणीतः अस्ति। अतः तेषां कृते अस्माभिः अपि नमनं कृत्वा अग्रे विषयं पश्यामः। मीमांसाशास्त्रविषयः इह खलु महर्षिणा जैमिनिना द्वादशलक्षण्यां पूर्वमीमांसायां धर्माधर्मावेव अनुष्ठान उपयोगितया विचारितौ। इह खलु इत्युक्ते अस्मिन् शास्त्रे खलु, अत्र ग्रन्थे खलु महर्षिणा जैमिनिना, भगवता महर्षिणा जैमिनिना परमकारुणिकेन भगवता जैमिनिना द्वादशलक्षण्याम् अर्थात 12 अध्यायेषु, 12 मीमांसा इति उच्यते। 12लक्षण्यां 12 अध्यायेषु, लक्षणशब्दः अध्यायवाचकः इति अस्माभिः पूर्वमेव श्रुतम्। अतः 12लक्षण्यां पूर्वमीमांसायां, पूर्वोत्तरभेदेन मीमांसायां द्वैविध्यम् अस्माभिः पूर्वमेव ज्ञातं। पूर्वमीमांसा अनन्तरम् उत्तरमीमांसा इति। पूर्वमीमांसे कर्मकाण्डविचारः अस्ति, उत्तरमीमांसे ज्ञानविचारः अस्ति इति। अतः पूर्वमीमांसायां धर्माधर्मावेव, कः विचारः इत्युक्ते धर्म और अधर्म, धर्माधर्मावेव अनुष्ठान उपयोगितया विचारितौ। मीमांसाशास्त्रं तावत् कर्मानुष्ठाननिमित्तम् उद्भूतम्, आविर्भूतम्। कर्मानुष्ठानकाले कुत्रापि सन्देहः भवति चेत् तस्य निवारणं कर्तव्यं चेत् तत्र मीमांसाशास्त्रसिद्धान्तः अपेक्षितः। अतः वेद अस्माभिः एवमपि श्रूयते, पदशास्त्रं, वाक्यशास्त्रं, प्रमाणशास्त्रम् इति शास्त्राणां त्रैविध्यं। पदशास्त्रं तु व्याकरणं भवति, शब्दानां व्युत्पत्तिः तत्र ज्ञायते। वाक्यशास्त्रम् इत्युक्ते मीमांसाशास्त्रं, यतोहि यत्र वाक्यार्थनिर्णयः क्रियते, वेदवाक्यानाम् अर्थनिर्णयः क्रियते। प्रमाणशास्त्रं तु नैयायिकानां न्यायशास्त्रं भवति, तत्र प्रमाणप्रमेयविचारः विशिष्य तत्र अनुवर्तते। अतः अत्र अस्मिन् शास्त्रे वेदवाक्यार्थनिर्णयः कृतः अस्ति। किमर्थम् इत्युक्ते धर्मानुष्ठानार्थं, धर्माधर्म उपयोगितया, अनुष्ठान उपयोगाय शास्त्रमिदं प्रवृत्तम्। अतः भगवता जैमिनिना धर्माधर्मावेव, अर्थात् 12 अध्यायेषु अपि क्रमेण धर्माधर्मस्वरूपः एव तत्र विशिष्य धर्माधर्मस्वरूपनिरूपणम् अस्मिन् शास्त्रे वर्तते। किमर्थम् अत्र प्रश्नः भवितुमर्हति, धर्मस्य तावत् निरूपणं भवितुमर्हति, किमर्थम् अधर्मस्यापि? धर्मस्य तु अनुष्ठान उपयोगार्थं ज्ञानमपेक्षते। कः धर्मः, किं तस्य लक्षणम् इत्यादिकम्। अधर्मस्य अनुष्ठानं न भवति खलु इत्युक्ते अधर्मस्य अनुष्ठानं न कर्तव्यम् इत्यत्रापि ज्ञानम् अपेक्षते। कः अधर्मः इति? एकन्तु अनुष्ठानार्थम्, एकन्तु त्यागार्थं। धर्मस्य अनुष्ठानम्, अधर्मस्य त्यागं। तदर्थं तत्र धर्माधर्मयोः निरूपणं शास्त्रे कृतमस्ति। अर्थात् एकस्य सिद्धे अपरस्य साक्षात् सिद्धं भवति, अर्थात् सिद्ध्यति। धर्मो नाम कः इति ज्ञायते चेत् तद्विरुद्धं सर्वम् अधर्मम्। तदर्थम् अग्रे लक्षणमपि उच्यते अनेन। तत्र वेदबोधित इष्टसाधनताको धर्मः यथा यागादिः। वेदेन प्रयोजनमुद्दिश्य विधीयमानो अर्थो धर्मः इति अस्माभिः पूर्वमेव न्यायप्रकाशादिषु अर्थसङ्ग्रहे एव ज्ञातमस्ति। वेदबोधित श्रेयस्साधनताकः धर्मः।
वेदबोधितत्वे सति श्रेयस्साधनताकत्वे सति अर्थत्वं धर्मत्वं चोदना लक्षणो अर्थो धर्मः। एवं प्रकारेण अस्माभिः विचारः पूर्वमेव ज्ञातः अस्ति। अत्रापि वेदबोधित इष्टसाधनताकत्वम् इष्टसाधनताको धर्मः इत्युक्ते कथम् इत्युक्ते इष्टं किं भवति इत्युक्ते पशुपुत्रादिकं स्वर्गादिकम् इष्टं वेदे बोधितमस्ति स्वर्गं प्राप्तव्यमिति। किन्तु स्वर्गः अथवा पशुपुत्रादयः धर्मस्वरूपेण न भवन्ति, तत्तु फलम् अस्ति। फलं धर्म नास्ति, किन्तु फलस्य साधनं यदस्ति वेदबोधित इष्टसाधनताको धर्मः, साधनस्यैव धर्मत्वं। साधनं कुत्र अस्ति इत्युक्ते यज्ञयागादिषु अस्ति, याग दान होमादिषु अस्ति। अतः धर्मो नाम अत्र क्रियावाचकः। मीमांसकमते क्रियारूपः धर्मः। अतः कर्मेति मीमांसकाः, तात् कर्म एव प्रधानं मीमांसाशास्त्रे। अतः कर्मसिद्धान्तप्रतिपादनमेव मीमांसाशास्त्रे भवति। अतः अत्र उच्यते वेदबोधित इष्टसाधनताको धर्मः यागादिः। यागः अनुष्ठीयते चेत् सः यागः वेदेन बोधितः अस्ति, इष्टस्य फलस्यापि साधनमस्ति। अतः युक्तम् अत्र लक्षणं तु युक्तं भवति। यथा यजेत स्वर्गकामः अथवा अग्निहोत्रं जुहुयात् स्वर्गकामः इत्यादिषु किम् अस्ति इत्युक्ते एकं वेदबोधितत्वम् अस्ति, अनन्तरं श्रेयः स्वर्गादि फलसाधनत्वं च अस्ति इति कृत्वा तत्र धर्मस्य लक्षणं सिद्धं भवति। एवं तद्विरुद्धं वेदबोधित अनिष्टसाधनताको अधर्मः। यतोहि धर्माधर्मावेव निरूपितौ इति निरूपितत्वात् धर्मस्य लक्षणं तु उक्तमस्ति। वेदबोधित इष्टसाधनताको धर्मः यथा यागादिः इति। इदानीम् अधर्मो नाम कः इत्युक्ते वेदबोधित अनिष्टसाधनताको अधर्मः, यथा कलञ्जभक्षणादिः। अर्थात् अनिष्टस्य साधनं, येन केनापि तावत् अनिष्टं फलं लभ्यते चेत् तत् साधनं किमस्ति, तस्य तावत् अधर्मत्वं व्यवहारम्। इदानीं कदाचित् कलञ्जभक्षणादिकम् अत्र उक्तमस्ति। कलञ्जभक्षणादिकम् इत्युक्ते रक्तलशुनादि भक्षणम् इति वक्तुं शक्यते। यथा रेड् प्याज् वा तथा व्यवहारः अस्ति। तस्य तावत् भक्षणेन किं भवति, अधर्मस्य अनुष्ठानम् इव भवति। यतोहि तत्तु निषिद्धमस्ति। एवमेव हिंसारूपं फलं, कदाचित् भवान् हिंसारूपं फलम् इच्छति, अन्येषां कृते हिंसाम् इच्छति, तदनुरोधेन यत्र कुत्रापि अनुष्ठानं करोति, तस्मै तावत् हिंसा भवतु इति। भवताम् अनुष्ठानं तु धार्मिकं, किन्तु फलं किं भवति, तस्मै हिंसा भवति इति कृत्वा हिंसारूपफलजनकत्वम् अस्मिन् साधने अस्ति इति कृत्वा तस्यापि अधर्मत्वम्। यतोहि न हिंस्यात् सर्वभूतानि इति वाक्यमस्ति, श्रुतिवाक्यं। येन केनापि यथा कथञ्चित् यस्य कस्यापि साधनेन अन्येषां हिंसा भवति चेत्, परपीडनं भवति चेत् तत्र फलं तावत् अनिष्टम्, इष्टं नास्ति, तत् अनिष्टं। भवतां कृते तु तस्य पीडा करणीया इत्येव स्यात्। उपायान्तरेषु सोऽपि एकः उपायः। यतोहि तत्र 64 विद्याः कलाः भवन्ति इति उच्यते खलु। तत्र तावत् तदन्तर्भूतत्वेन भवतां कृते तस्य हननं कर्तव्यं, तस्य नाशं कर्तव्यं, तस्य वैरिणां मरणं कर्तव्यं, मारणं कर्तव्यम् इत्यादिकं कदाचित् इच्छा स्यात्। तदर्थं वेदे उपायः अस्ति। तदर्थं शेनेन अभिचरन् यजेत इति शेनयागः अनुष्ठीयते, वैरिमरणानुकूलव्यापारः तत्र भवति। किन्तु फलं तावत् अन्यस्मै पीडां ददाति, अन्यस्य तावत् हननं करोति, नाशं करोति चेत् तत् तावत् अधर्मत्वेन, फलत्वेन अधर्मत्वं
अनुष्ठानत्वेन धर्मत्वेपि फलत्वेन अधर्मत्वम् इति कदाचित् शास्त्रेषु व्यवहारः दृश्यते। अतः शयनयागः धर्मः अपि भवति अधर्मोऽपि भवति। धर्मः कथम् इत्युक्ते अनुष्ठानयोग्यत्वात् अनुष्ठीयते, सः उपायः भवद्भिः चितः। किन्तु वैरिमरणानुकूलव्यापारः हिंसारूपफलजनकत्वात् तस्य अधर्मत्वम् इत्यपि स्वरूपतः धर्मत्वेपि तस्य तावत् अधर्मत्वमपि तत्र अस्ति इति। अर्थात् अनिष्टसाधनं किम् अस्ति, अनिष्टं यत् प्राप्यते तस्य साधनं किम् अस्ति तद् सोऽपि अधर्मः इति शास्त्रे व्यवहारः दृश्यते। तयोश्च इदानीं धर्माधर्मयोः किं प्रमाणम् इत्यत्र विचारः। वेदो किलो धर्ममूलम् स्मृतिशीले च तद्विदाम् उच्यते खलु। धर्मशास्त्रे प्रायः श्लोकः दृश्यते। तस्मिन् वेदे अथवा धर्माधर्मयोः किं प्रमाणं, केन प्रमाणेन भवान् अयं धर्मः अयम् अधर्मः इत्यादिकं वदति इत्युक्ते तत्र वेदः स्मृतिः आचारश्च। धर्मे किं प्रमाणम् इत्युक्ते अलौकिकः अपौरुषीयात्मकः वेदः एवं स्मृतिग्रन्थाः अनन्तरम् आचारश्च शिष्टाचारश्च प्रमाणं भविष्यति। अनन्तरं तत्र वेदः स्वतन्त्ररूपेण प्रमाणं। वेदः साक्षात् श्रुतिः इति अस्माभिः श्रवणात् श्रुतिः इति उच्यते। वेदः गुरुपरम्पराद्वारा प्राप्तः अस्ति। यः कल्पः सः कल्पपूर्वः इति न्यायेन अत्र तावत् किं भवति, वेदस्य तावत् शाश्वतत्वात्, वेदस्य तावत् सर्वदा नित्यत्वाच्च वेदः सर्वेषां कृतेपि प्रमाणं भवति। वेदादेव अनन्तरं शास्त्राणि, अनन्तरं स्मृतिग्रन्थाः, अनन्तरं पुराणानि, अनन्तरम् इत्यादयः सर्वेपि आर्षवाङ्मयं सर्वं तावत् वेद आधारेण भवति। वेदविरुद्धं यदस्ति तस्य तावत् अस्माभिः धर्मत्वं नाङ्गीक्रियते। वेद अविरोधिनः यः ये ग्रन्थाः सन्ति तेषां तावत् प्रामाण्यम् अङ्गीक्रियते। वेद अविरुद्ध स्मृतीनाम् आचाराणाञ्च विशिष्य अस्माभिः अत्र प्रमाणत्वेन स्वीकर्तुं शक्यते। तत्र वेदः स्वतन्त्रेण प्रमाणं, वेदः साक्षात् प्रमाणं। सर्वप्रमाणानां वेदः मूलं। सर्वेषां ग्रन्थानां सर्वेषामपि मूलं किं भवति इत्युक्ते वेदः। इतरौ तु वेदमूलकतया, इतरौ इत्युक्ते अत्र यदुक्तमस्ति स्मृतिः सदाचारः इत्यादीनां तावत् वेदमूलकत्वेन प्रामाण्यं। तेषां तावत् एण्ट्री साक्षात् न भवति, किन्तु वेद आधारेण भवति। वेदः अङ्गीक्रियते ओके इति उच्यते चेदेव तेषां प्रामाण्यम्। अतः वेदमूलकतया तेषां प्रामाण्यम्। इदानीं वेदस्य तावत् द्वैविध्यम् इति विचारः अत्र उपस्थापितः अस्ति। तत्र वेदो द्विविधः, मन्त्ररूपः ब्राह्मणरूपश्चेति। जानन्ति मन्त्रब्राह्मण उभयात्मकोऽयं वेदः इति आपस्तम्भेनापि उक्तमस्ति। तत्र दृश्यते मन्त्ररूपो ब्राह्मणरूपश्च। मन्त्ररूपः पृथक् भवति, ब्राह्मणरूपः च पृथक् भवति। एकस्मिन् वेदे मन्त्रः एवं ब्राह्मणः उभयोः अपि तत्र विधानम् अस्ति इत्यर्थः। तत्र प्रयोगकालीन अर्थस्मरणहेतुतया मन्त्राणाम् उपयोगः इति उच्यते। मन्त्राणां कः उपयोगः? मन्त्रः इति कस्य नाम भवति? मन्त्रस्य लक्षणं किम् इत्युक्ते भवद्भिः ज्ञातमस्ति। कः मन्त्रस्य लक्षणं किं? प्रयोगसमवेत द्रव्यदेवतादि स्मारकाः मन्त्राः। यागस्य रूपद्वयं भवति, द्रव्यं देवता च। अनुष्ठानकाले द्रव्यं देवता उभयोः तावत् सिद्धिः अपेक्षते। अतः मन्त्रं तावत् मन्त्रः किं करोति इत्युक्ते प्रयोगकाले अनुष्ठेयपदार्थस्य तावत् स्मारणं करोति। स्मारकाः मन्त्राः इति। प्रयोगकालीन द्रव्यदेवतादि स्मारकाः मन्त्राः।
अर्थस्मारणमेव अत्र प्रयोजनं। मन्त्राणाम् उच्चारणं किमर्थम् इत्युक्ते दृष्टार्थं वा अदृष्टार्थं वा मन्त्राणाम् उच्चारणं दृष्टार्थं। दृष्टं फलं किम् इत्युक्ते मन्त्रोच्चारणेन किं मिलति? द्रव्यदेवतादिस्मरणं भवति। सत्यं, द्रव्यदेवतादिस्मरणं तत्र दृष्टं प्रयोजनमस्ति। अतः विवक्षितवचनाः मन्त्राः। मन्त्राणां तावत् अर्थः विद्यते। किं प्रयोजनं? प्रयोगकाले द्रव्यदेवतादिस्मारकत्वमेव तेषां प्रयोजनं, स्मारणमेव तेषां प्रयोजनम्। अतः मन्त्राणां विचारः अग्रेपि अस्ति इति कृत्वा वक्ष्यते इति उक्तं। प्रयोगो नाम अनुष्ठानं तत्कालीनम् इत्यर्थः। तत्काले प्रयोगकाले अनुष्ठानकाले द्रव्यदेवतादि स्मारकाः मन्त्राः। अनन्तरं विधायकं वाक्यं ब्राह्मणं, विधिवाक्यं ब्राह्मणम्। इदानीं मंत्रब्राह्मण उभयात्मकमिति उक्तमस्ति खलु। मंत्रस्य लक्षणम् उक्तं, प्रयोजनमपि ज्ञायते, अग्रेपि उच्यते च। इदानीं विधायकं वाक्यं ब्राह्मणम्, अर्थात् विधिवाक्यं ब्राह्मणं। ब्राह्मणवाक्यं किम् इत्युक्ते, लक्षणं किम् इत्युक्ते विधायकं वाक्यम् अथवा विधिः, अर्थवादः अथवा एवं प्रकारेण अवशिष्टानि यद् भवन्ति। विधिवाक्येषु अपि भेदः अस्ति, ब्राह्मणवाक्येषु भेदः अस्ति, तद् दृश्यते अग्रे। भवतां परीक्षायां कदाचित् ब्राह्मणस्य लक्षणं किम् इति उच्यते चेत् ब्राह्मणः इत्युक्ते एवं ब्राह्मणः नास्ति, जातिब्राह्मणः नास्ति। ब्राह्मणः इत्युक्ते वेदस्य एकः भागः अस्ति, मंत्रातिरिक्त मंत्र अवशिष्टभागः, मंत्रातिरिक्तभागः एव ब्राह्मणभागः। ब्राह्मणस्य लक्षणं किम् इत्युक्ते विधायकं वाक्यं ब्राह्मणम् इति वक्तव्यं। ब्राह्मणस्य लक्षणं किम् इत्युक्ते ब्राह्मणः एवं वेषं धरति, तिलकं स्थापयति इत्यादिकं तथा नास्ति। अवगतं? तत्र तच्छेषो अर्थवादः, विधिशेषः। विधायकं वाक्यं ब्राह्मणं, विधिशेषश्च अर्थवादः इति उच्यते। अर्थवादानामपि लक्षणं भवद्भिः ज्ञातं। किम् अस्ति अर्थवादस्य लक्षणं? प्राशस्त्यनिन्दा अन्यतरं बोधकं वाक्यम् अर्थवादः। विधिनिषेधसन्निधौ अप्राशस्त्य बोधकतया पुरुषप्रवर्तक निवर्तकत्वेन धर्मे अर्थवादवाक्यानां प्रामाण्यम्। अर्थवादः विधिशेषः अस्ति, विधेः अवशिष्टभागः। यथा वायुव्यं श्वेतमालवेत भूतिकामः इत्यत्र वायुर्वैक्षेपिष्टा देवता वायुमेव स्वेन भागधेयेनोपधावति स एवैनं भूतिं गमयति। एवमेव अस्ति खलु। एतानि वाक्यानि तावत् अवशिष्टानि वाक्यानि तत्र अर्थवादवाक्यत्वेन प्रसिद्धानि सन्ति। तस्य विधेयप्राशस्त्य प्रतीतिजननद्वारा विधिवाक्यैकवाक्यतया प्रामाण्यमिति उच्यते। यत्र तावत् विधिवाक्यमस्ति अर्थवादवाक्यमपि अस्ति चेत् तत्र विधि अर्थवादवाक्यद्वयोर्मध्ये परस्परसम्बन्धः भवति, वाक्यैकवाक्यता इति उच्यते। विधिवाक्यम् अर्थवादवाक्यम् अपेक्षते, अर्थवादवाक्यमपि विधिवाक्यम् अपेक्षते। अतः विध्यर्थवादवाक्ययोः एकवाक्यत्वम् अङ्गीकृत्य यः क्षिप्रगामी वायुः अस्य हविषः देवता अस्ति तमुद्दिश्य तावत् अस्माभिः यज्ञः अनुष्ठीयते चेत् सः शीघ्रं फलं ददाति इति तावत् अन्वयद्वारा तत्र अर्थवादवाक्यानां तादृशप्राशस्त्यप्रतीतिबोधनद्वारा विधिशेषस्य तावत् प्रामाण्यम् अङ्गीक्रियते। एवमेव निषेधसन्निधौ पठितानामपि उदाहरणं मिलति। सोरोदीत् यदरोदि बर्हिषि रजतं न देयम् इति एकं वाक्यमस्ति, अर्थवादवाक्यं। बर्हिषि रजतं न देयम्, बर्हिषि नामक यज्ञे रजतदानं न कर्तव्यमिति। करोति चेत् किं भवति? सोरोदीत् यदरोदीत् तद्रुद्रस्य रुद्रत्वं, तस्य गृहे तावत् संवत्सरपर्यन्तं रोदनं भवति, यः ददाति तस्य गृहे। तथा वदति चेत् कोऽपि कर्तुं दानं कर्तुम् इच्छति वा? रजतस्य दानं न इच्छति। अर्थात् पुरुषस्य निषिद्धकर्मणि पुरुषस्य निवर्तकत्वेन तस्य प्रामाण्यम्। अत्र निन्दितार्थबोधकतया धर्मे प्रामाण्यम्। अत्र त्यागः एव फलं भवति। एवं प्रकारेण ब्राह्मणवाक्येषु तावत् भेदाः अपि प्रदर्शिताः सन्ति। ब्राह्मणवाक्यं च अनेकविधं। कर्मोत्पत्तिवाक्यं, गुणवाक्यं,
फलवाक्यं फलाय गुणवाक्यं सगुणकर्मोत्पत्तिवाक्यम् इत्यादि भेदेन। इदानीं तत्र कर्मोत्पत्तिवाक्यं कर्मोत्पत्तिवाक्यस्य लक्षणं किं भवति? उत्पत्तिविधि। उत्पत्तिविधिलक्षणम् उत्पत्तिविधेः लक्षणं किमस्ति? कर्मस्वरूपमात्रबोधको विधिः उत्पत्तिविधिः। డైరెక్ట్ రిపోర్ట్ మొన్న మీరు సంతకం పెట్టారు, అది కనబడలేదని గోపి మళ్ళీ పుచ్చుకోండి. ఓకే, మన ఎస్సీ ఓకే ఓకే. इदानीं कर्मोत्पत्तिवाक्यं कर्मणः उत्पत्तिवाक्यं। कर्मणां उत्पत्तिवाक्यम् इत्युक्ते कर्म इत्युक्ते किम् अपेक्षितं भवति? द्रव्यं देवता। अतः अत्र उच्यते तत्र येन वाक्येन इदं कर्म कर्तव्यम् इति बोध्यते तत् कर्मोत्पत्तिवाक्यं। प्रथमम् उगमम् अपेक्षते, कर्म अनुष्ठानं कर्तव्यं। किं कर्म अनुष्ठानं कर्तव्यम् इत्युक्ते एकं वाक्यम् अपेक्षते तत्र एतत् कर्म अनुष्ठेयम् अनुष्ठानं कर्तव्यम् इति। तर्हि किं कर्म इत्युक्ते तदेव उच्यते, तदा एव आरम्भः, तस्य उत्पत्ति पूर्वमस्ति इति केन वाक्येन बोधितः अस्ति तत् तादृशं वाक्यं कुत्रापि मिलति चेत् वेदे भवद्भिः ज्ञातव्यं तत् उत्पत्तिवाक्यम्, अस्य कर्मणः उत्पत्तिवाक्यम् अस्ति। यदा अग्नेयो अमावास्यायां पौर्णमास्यायां च च्युतो भवति आग्नेयागस्य दर्शपूर्णमासेष्टिमध्ये, तदा कर्मणः उत्पत्तिवाक्यम् इत्युक्ते तस्मिन् उत्पत्तिवाक्ये प्रायः अधिकाधिकं किं भवति इत्युक्ते द्रव्यं वा देवतां वा द्रव्यदेवता उपयोगः तावत् कर्मस्वरूपस्य ज्ञानं तत्र मिलति इत्यर्थः। येन वाक्येन इदं कर्म कर्तव्यम् इति बोध्यते तत् कर्मोत्पत्तिवाक्यं। यथा अग्निहोत्रं जुहोति, अग्निहोत्रं जुहोति इत्यत्र अग्निहोत्र होमं भावयेत् इति वाक्यार्थः। एतत् वाक्यम् अग्निहोत्रकर्मणः उत्पत्तिवाक्यम्। अग्निहोत्रहोमः कर्तव्यतया विधीयता इति कर्मोत्पत्तिवाक्यमिदम्। अग्निहोत्रकर्मणः अनुष्ठानम् अवश्यं कर्तव्यत्वेन विधानमस्ति इति कृत्वा उत्पत्तिवाक्यं कर्मोत्पत्तिवाक्यम्। अत्र कर्मणः उत्पत्तिवाक्यमस्ति। किं कर्म कर्तव्यम् इत्युक्ते अग्निहोत्रं कर्म कर्तव्यम्। अनेनैव वाक्येन बोधः सिद्धः अस्ति। अतः एतत् अग्निहोत्रकर्मणः उत्पत्तिवाक्यम्। उत्पत्तिवाक्यं कीदृशम् इत्युक्ते येन वाक्येन इदं कर्म कर्तव्यम् इति विधानमस्ति तत् वाक्यम् उत्पत्तिवाक्यम्। उदाहरणम् अग्निहोत्रं जुहोति। अग्निहोत्रं जुहोति इत्यत्र कीदृशं वाक्यम् इति कदाचित् प्रश्नः भवति चेत् कर्मोत्पत्तिवाक्यम् इति भवद्भिः ज्ञातव्यम्। अतः इदानीम् एतेषां तावत् ब्राह्मणवाक्यानां भेदः यः अस्ति सः भेदः एकस्मिन् स्थाने लेखनीयः। तस्य पुरतः तावत् तस्य उदाहरणानामपि एकं लीस्ट् कर्तव्यं। तेन किं भवति, ओहो कर्मोत्पत्तिवाक्यम् इत्युक्ते एवं, तस्य लक्षणमपि किञ्चित् अनन्तरं ज्ञातुं शक्यते। एवं गुणवाक्यम् इत्युक्ते विहिते कर्मणि तदङ्गतया द्रव्यदेवता विधायकं वाक्यं गुणवाक्यं। यथा दद्ना जुहुयात्। विहिते कर्मणि कर्म विधानमस्ति। इदानीम् उत्पत्तिवाक्यद्वारा कर्म उत्पत्तिवाक्यद्वारा प्राप्तमस्ति अग्निहोत्रं जुहोति इत्यनेन। इदानीं विहिते कर्मणि यत्र कर्म प्रमाणान्तरेण प्राप्तमस्ति तत्र प्राप्तकर्मोद्देश्येन गुणमात्रस्य विधानं भवति। तत्र गुणविधिः इति अस्माभिः पूर्वम् अधीतं। कुत्र अर्थसङ्ग्रहाय न्यायप्रकाशादिषु अपि अस्ति। यत्र कर्म प्रमाणान्तरेण प्राप्तमस्ति प्राप्तकर्मोद्देश्येन गुणमात्रस्य एव विधानं भवति तत्र गुणविधिः इति। एतत्तु पूर्वमेव अवगतम्। इदानीम् अत्र कथं वदति इत्युक्ते गुणवाक्यम् इत्यनेन वाक्येन तस्य विवरणं ददाति। कथं? विहिते कर्मणि, विहितं कर्मणः विधानमस्ति। अग्निहोत्रं जुहोति इत्यनेन प्राप्तमस्ति कर्म, प्राप्तकर्मोद्देशेन। अवगतं? विहिते कर्मणि तदङ्गतया, कर्मणः अङ्गतया द्रव्यदेवतादिविधायकं
वाक्यं गुणवाक्यं द्रव्यं वा देवतां वा विधानं करोति चेत् तादृशं वाक्यं किं भवति गुणवाक्यम् इति उच्यते अत्र उदाहरणं दत्तमस्ति दद्ना जुहोति गुणविधेः उदाहरणं किम् इत्युक्ते दद्ना जुहोति अर्थात् वाक्यार्थः कथं भवति दद्ना होमं भावयेत् इत्युक्ते होम प्राप्तहोमोद्देशेन गुणमात्रस्य विधानं भवति अतः अत्र गुणविधिः इति उच्यते अथवा गुणवाक्यम् इति अत्र परिभाषायाम् उक्तमस्ति अनेन ज्ञायते अग्निहोत्रहोमोद्देशेन दद्नः विधानं भवति दद्ना अग्निहोत्रहोमं भावयेत् इति वाक्यार्थः भवति अत्र होममुद्दिश्य अंगतया दधि विधीयता इति गुणवाक्यमिदं होममुद्दिश्य अतः एव उक्तं मया पूर्वं कर्म प्राप्तमस्ति अग्निहोत्रं जुहोति इत्यनेन तत्र प्राप्तकर्मोद्देशेन प्राप्तहोमोद्देशेन केवलं गुणस्य विधानं भवति दद्नः तावत् होमोद्देश्यत्वम् अत्र ज्ञायते होमम् उद्दिश्य दद्नः विधानमस्ति अतः दद्ना होमं भावयेत् दद्ना इत्यत्र तृतीया विभक्तिः अस्ति होमं भावयेत् इत्यत्र द्वितीया साध्यत्वं ज्ञायते अतः दद्ना होमं भावयेत् इति वाक्यार्थः अत्र सिद्ध्यति कर्माङ्गतया विहितत्वमेव ददेः गुणत्वं कथं केवलं दद्ना जुहोति इति वाक्यम् अस्माभिः श्रूयते होमाङ्गत्वं सिद्ध्यति वा इत्युक्ते तथा नास्ति गृहेपि अस्माकं गृहे दधि अस्ति दद्ना जुहोति इति वदामि अङ्गत्वं सिद्ध्यति वा इत्युक्ते तन्नास्ति तत्र कथं न सिद्ध्यति इत्युक्ते यावत्पर्यन्तं दद्नः होमे विनियोगः न भवति तावत्पर्यन्तं तस्य अङ्गत्वं नास्ति सर्वत्र एवमेव द्रव्यं गृहे अस्ति चेत् होमः सिद्ध्यति वा होमानुष्ठाने काले यदा विनियोगः क्रियते विनियोगेनैव तावत् तस्य तात्पर्यसिद्धिः भवति तस्य अङ्गत्वं सिद्ध्यति प्रधानोद्देशेन गुणस्य विधानं कर्तव्यं तदा एव तत्र सार्थक्यं च अतः कर्माङ्गतया विहितत्वमेव दद्यादेः गुणत्वम् इति किमर्थम् इत्युक्ते एकं प्रधानं भवति एकं गुणं भवति प्रधानं किम् इत्युक्ते होमः होमोद्देशेन गुणत्वेन विधानम् अङ्गत्वेन विधानं शेषत्वेन विधानं कस्य इत्युक्ते दद्नः भवति अतः यदुद्दिश्य विधीयते तत् तस्य अङ्गम् इति अङ्गत्वलक्षणमपि वदन्ति अङ्गं नाम किम् इत्युक्ते अङ्गं नाम पारार्थ्यं नाम परोद्देश्यप्रवृत्तपुरुषकृतिसाध्यत्वम् इत्यादिकं तत्र अग्रेपि आगच्छति अयं विचारः अत्र होमस्य उद्देश्यत्वं नाम मानान्तरप्राप्तत्वे सति विधेय अन्वयितया निर्देश्यत्वं होमस्य उद्देश्यत्वम् उच्यते अत्र त्रिकम् इति उच्यते एकं होमस्य उद्देश्यत्वं नाम मानान्तरप्राप्तत्वे सति होमः मानान्तरेण प्राप्तः अग्निहोत्रं जुहोति इत्यनेन सत्यं मानान्तरप्राप्तत्वे सति विधेय अन्वयितया विधेयस्य अन्वयितया निर्देश्यत्वम् अस्ति इत्यतः होमस्य होमोद्देशेन दद्नः विधानं भवति अथवा उद्देश्यत्वं ज्ञायते तस्यैव मानान्तरप्राप्तस्य पुनः कथ्यते चेत् कथनं रूपत्वम् अनुमाद्यत्वम् अत्र अनुमाद्यत्वमपि अस्ति मानान्तरप्राप्तस्य तस्यैव मानान्तरप्राप्तस्य पुनः कथ्यमानरूपत्वात् अनुमाद्यत्वम् एकदा श्रुतस्य पुनः श्रवणं क्रियते चेत् किं भवति अनुवादः इति उच्यते प्राप्तस्यैव पुनः बोधः भवति चेत् किं भवति अनुवादः अतः अनुवाद्यत्वम् इति द्वयम् एकम् उद्देश्यत्वम् अनन्तरम् अनुवाद्यत्वम् उभयमपि प्राप्तम् अनन्तरं दद्यादिगुण अन्वयितया प्राधान्यञ्च दद्यादिगुणस्य तावत् अनुवादतया प्राधान्यञ्च एतत् अग्निहोत्रं जुहोति इत्यत्र दद्ना होमं भावयेत् इति अस्माभिः उच्यते चेत् होमस्य एकम् उद्देश्यत्वम् अनन्तरं विधेयत्वम् अनन्तरं प्राधान्यत्वम् इति त्रयम्
एतत् उद्देश्यत्व विधेयत्व अनन्तरम् अनुमाद्यत्वम् उद्देश्यत्वम् अनुमाद्यत्वं प्राधान्यं च कुत्र अस्ति इत्युक्ते होमे अस्ति होमं भावयेत् इत्यत्र होमे अस्ति एतत् अस्माभिः ज्ञातव्यम् अनन्तरं दद्यादेः दद्ना इत्यत्र दद्ना होमं भावयेत् इत्यत्र वाक्यार्थः अस्माभिः होमं भावयेत् इत्यत्र होमस्य तावत् साध्यत्वमस्ति होमस्य तावत् उद्देश्यत्वमस्ति अनन्तरम् अनुमाद्यत्वमस्ति अनन्तरं प्रधानञ्च विद्यते इदानीं दद्यादेः किम् अस्ति इत्युक्ते दद्यादेः मानान्तर अप्राप्तत्वादत्रैव विधेयत्वम् अत्रैव प्राप्तं दद्ना जुहोति इत्यनेनैव प्राप्तमस्ति पूर्वं न प्राप्तम् अतः प्रमाणान्तर अप्राप्तार्थबोधकत्वात् विधेयत्वं कस्य दद्नः दद्ना जुहोति इत्यत्र दद्नः अत्रैव प्राप्तिः अस्ति इति कृत्वा प्रथमं तावत् विधानमस्ति इति कृत्वा विधेयत्वम् अनन्तरं होमसाधनत्वाच्च होमापेक्षया गुणत्वं होमस्य साधनत्वमस्ति होमस्य अङ्गमस्ति होमोद्देश्येन अनुष्ठानं भवति इति कृत्वा गुणत्वं ज्ञायते अनन्तरं पुरुषेण अनुष्ठीयमानत्वात् उपादेयत्वं पुरुषेण अनुष्ठीयमानत्वात् दद्ना होमं कः करोति पुरुषः होमः अस्ति दधी अस्ति एवमेव अस्ति चेत् न भवति खलु तत्तावत् क्रियारूपं विनियोगः कदा भवति इत्युक्ते पुरुषेण यदा अनुष्ठानं क्रियते तदा भवति अतः पुरुषेण अनुष्ठीयमानत्वात् उपादेयत्वं चेति अत्र मानान्तर प्राप्तत्वं मानान्तर अज्ञातत्वम् अप्राप्तत्वं च अज्ञातत्वमिति बोध्यम् अतः प्रमाणान्तर अप्राप्तत्वं नाम प्रमाणान्तर अज्ञातत्वं मानान्तर प्राप्तत्वं नाम प्रमाणान्तर ज्ञातत्वम् अतः इदानीं होम दद्ना होमं भावयेत् इत्यत्र अस्माभिः होमं भावयेत् इत्यत्र प्रथमं होमम् इत्यत्र उद्देश्यत्वमस्ति अनन्तरम् अनुवाद्यत्वमस्ति अनन्तरं प्राधान्यञ्च अस्ति अवगतं दद्ना इत्यत्रापि त्रयमस्ति प्रथमं विधेयत्वमस्ति अनन्तरं गुणत्वमस्ति अनन्तरम् उपादेयत्वमस्ति एतत् स्पष्टरूपेण विलिख्य स्थापनीयं दद्ना अग्निहोत्रं जुहोति दद्ना जुहोति अग्निहोत्रं जुहोति इत्यत्र अग्निहोत्रहोमेन इष्टं भावयेत् वाक्यार्थः दद्ना जुहोति इत्यत्र दद्ना होमं भावयेत् अत्र दद्नः दद्ना इत्यत्र विधेयत्वं गुणत्वं अनन्तरम् उपादेयत्वम् एतत् लेखनीयं त्रयं होमम् इत्यत्र उद्देश्यत्वम् अनुवाद्यत्वं प्रधानत्वम् एतत् त्रयमपि लेखनीयम् अवगतम् एकस्य तावत् कर्मणः एतदेव त्रिकद्वयम् इति उच्यते त्रिकद्वयं दद्ना जुहोति इत्यत्रापि त्रिकम् अस्ति केते विधेयत्वं गुणत्वम् अनन्तरम् उपादेयत्वं होमं भावयेत् होमम् इत्यत्रापि त्रिकमस्ति ते के त्रिकम् उद्देश्यत्वम् अनन्तरम् अनुवाद्यत्वम् अनन्तरं प्रधानत्वम् अतः अत्र त्रिकम् अत्र त्रिकं वाक्यार्थम् अस्माभिः पश्यामः चेत् एतत् विरुद्धं भवति चेत् तत्र विरुद्धत्रिकद्वयम् इति उच्यते विरुद्धं न कर्तव्यम् इत्यर्थः विरुद्धकरणेन दोषः भवति इति उच्यते अतः एतत् अस्माभिः ज्ञातव्यमस्ति अग्रे अस्माभिः पश्यामः फलवाक्यं कथमस्ति इति एतदपि अग्रिमकक्षायाम् अस्माभिः ज्ञातुं शक्यते अनन्तरं पश्यामः सूर्यनारायणं वन्दे देवीं त्रिपुरसुन्दरीं गुरून् अधिगतार्थाश्च निरन्तरम् अहं भजे नमो नमः।